हरि ओम। ओम यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। अयमान्याः सुर सरस्वती भण्डागारस्य रक्षणे पोषणे च दत्तचित्ताः भारतस्य लब्धप्रतिष्ठाः विद्वांसः व्यासश्री परिवारस्य महामान्याः उपदेष्टारः। भवन्तः सर्वे जानन्ति व्यासश्री परिवारस्य इयं यात्रा वर्षत्रयात् प्राक् एव प्रारब्धा। सर्वेषां शास्त्राणां यद् गहनतत्त्वं वर्तते अपि च शास्त्राणां या धारा छात्र उपयोगिनी वर्तते तां धाराम् उररीकृत्य अत्र शास्त्रचर्चा चलति। कदाचित् घण्टात्मिका शास्त्रचर्चा, कदाचित् प्रश्नोत्तर कार्यक्रमः, कदाचित् तु पुरस्कारादि प्रदानार्थं कार्यक्रमः अस्माभिः एव समायोज्यते। अद्य सौभाग्यात् अस्माकं महामान्याः विद्वांसः भारतीय दर्शन शास्त्रेषु कृतभूरि परिश्रमः तलस्पर्शि विद्वांसः वाराणसेय परंपरायाः महन्तः विद्वांसः कृतविद्याः आचार्याः ब्रजकिशोर त्रिपाठी महोदयाः समागताः सन्ति। मान्यानां मुखारविन्दात् या वैखरी समागमिष्यति सा वैखरी ख्यातिवादस्य उपरि याः शङ्का वर्तते तां शङ्काम् अवश्यं दूरीकरिष्यति नास्त्यत्र सन्देहस्य अवसरः। अस्माकं मित्रवर्यात् सुधाकर मिश्रवर्यात् अस्माभिः श्रुतं तेषाम् आचार्याणां पाण्डित्यं, तेषाम् आचार्याणां शास्त्रमथन कौशलम्। अतः अस्माकम् अनुरोधं स्वीकृत्य ते अद्य समागताः सन्ति। मान्याः भवन्तः जानन्ति अत्रैव वेदम् आधारीकृत्य 30 व्याख्यानानि, वेदांत शास्त्रं भारतीय दर्शनम् उररीकृत्य 30 व्याख्यानानि, साहित्य शास्त्रम् उररीकृत्य 30 व्याख्यानानि, व्याकरण शास्त्रम् उररीकृत्य 30 व्याख्यानानि, पुनश्च धर्मशास्त्रम् उररीकृत्य 10 व्याख्यानानि अस्माभिः आयोजितानि। इदानीं शास्त्रसभायामपि प्रायशः 8 विषयेषु शास्त्रसभा अस्माभिः समायोजिता। शास्त्रसभायाः या धारा वर्तते भवन्तः जानन्ति आदौ एव ये आचार्याः सन्ति ते आचार्याः एव अर्धघण्टात्मकं वा 40 निमेषात्मकं स्वकीयं विषयम् उपस्थापयिष्यन्ति। तदनन्तरं प्रश्नोत्तर कार्यक्रमे ये युवानः विद्वांसः सन्ति ते समागत्य प्रश्नान् उपस्थापयिष्यन्ति, समाधानमपि ते करिष्यन्ति। इयमेव परम्परा, प्राचीन परम्परा, गुरुकुल परम्परा, शास्त्र रक्षण परम्परा। अतः व्यासश्री परिवारेण एषा परम्परा इदानीं समायोज्यते। मान्याः अस्माकं ये सभापतयः सन्ति इदानीं मार्गे सन्ति, एतदर्थं ते तु कालान्तरे अस्माभिः सह संयुक्ताः भविष्यन्ति। महामान्यः आचार्य हरिकृष्ण सत्पथी महोदयाः बहूनां विश्वविद्यालयानाम् एव कुलपतयः मान्याः इदानीम् अस्माभिः सह सन्ति। अन्ये आचार्याः गुरवः येषां कंठे सदा सर्वदा सरस्वती निवसति ते आचार्याः प्रमोदचन्द्र मिश्रवर्याः श्रीजगन्नाथ संस्कृत विश्वविद्यालयस्य आचार्यजराः अस्माभिः सह संयुक्ताः सन्ति। आचार्य सत्यनारायण आचार्यवर्याः तिरुपतीयाः अस्माभिः संयुक्ताः सन्ति। हरिश्चन्द्र होत्रुपादा अस्माभिः सह संयुक्ताः सन्ति। विवेक कर्मकार महोदया अस्माभिः संयुक्ताः सन्ति। रायगंज विश्वविद्यालयस्य प्रशांत कुमार महोला महोदया ये तु अद्य अस्माकं पुरस्तात् स्वकीयं प्रतिस्पन्दम् उपस्थापयिष्यन्ति। प्रश्नोत्तर कार्यक्रमे ये विद्वांसः अस्माकं मित्रमणयः छात्रकल्पाः एव विद्वांसः सन्ति ते भवन्ति श्रीमान् विवेक कर्मकार महोदयः, अपि च अस्माकं मित्रमणयः नवीनतया एव एसोसिएट प्रोफेसर पदेन नियुक्ताः सन्ति आचार्य सुधाकर मिश्रवर्याः। अस्माकं मनसि अपुरन्तम् आनन्दं जायते। किमर्थमिति कृते अस्माकमेव कनिष्ठ भ्राता अद्य गमिष्यति एसोसिएट प्रोफेसर पदे। अस्तु, शास्त्रचर्चायाम् एतेषाम् आचार्याणां महान् प्रवेशः वयं जानीमः। अस्माभिः सह दुर्गाशरण रथ महोदया सन्ति। इदानीं झटित्येव एतावत् वैदिकीं
वाचमुपस्थापयिष्यन्ति अस्माभिः सह सन्ति आचार्याः प्रशांत कुमार महला महोदयादि तावत् प्रतिस्पन्दम् उपस्थापयिष्यन्ति अस्माभिः सह सन्ति आचार्याः उमाकान्त पण्डावर्यादि तु शान्तिमन्त्रम् उपस्थापयिष्यन्ति अपि च धन्यवादार्थमद्य नवीनतया एव समागताः अस्माभिः सह सन्ति छात्रकल्पः आचार्याः प्रदीप वाघ महोदयः सर्वेषां कृते इदानीं स्वागतं व्याहरामि किन्तु विधिवद्धतया स्वागतवाक्यम् उपस्थापयिष्यन्ति आचार्य प्रमोदचन्द्र मिश्र वर्यः। इदानीं वैदिकमङ्गलेन कार्यक्रमं प्रारम्भयितुम् अहम् अनुरुन्धे तिरुपतीयाः वैदिकाः दुर्गा शरणरथ महोदयाः आचरिष्यामः। ओम विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्न आशुभ। ओम अग्रे नयस्सु पथाराय अस्मान् विश्वानि देव वयुनानि विद्वान् यूयो जस्मत्युहुराणमेनं भूयिष्ठां ते नम उक्तिं विधेम। ओम शांति शांति शांति। ओम इदानीं हम सम्प्रार्थे अस्माकं गुरुचरणः प्रमोदचन्द्र मिश्रवर्यः सन्ति तावत् सर्वेषाम् उपस्थितानाम् अतिथिनां पुनश्च अस्माकं गविसकानां स्वागतं करिष्यन्ति आचार्यः प्रमोदचन्द्र मिश्रवर्यः। चतुर्मुखमुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः व्यासश्री परिवारस्य अध्यक्षाः अस्तीव कार्यक्रमस्य अपि दिग्दर्शकाः सभापतयः आचार्याः हरे कृष्ण सतपति महोदयाः उपस्थिताः विद्वत्प्रवराः सर्वेषां स्वागतं विधीयते। आदौ आचार्याणां सतपति महोदयानां स्वागतं क्रियते। जानन्ति भवन्तः सर्वदा एव सभासु एतेषाम् अस्माकं अध्यक्षवर्याणाम् अनेकासु सभासु समुपस्थितिः प्रतिदिनं जायते। तत्र सर्वे विद्वांसः प्रमुदिताः भवन्ति तेषां भारतीं समाकर्ण्य। अतः नित्यं नवनवैर्भावैः ये सतां हृदयस्थलं रञ्जयन्ति बुधास्ते वै वन्दनीया मुहुर्मुहुः। एवं भूतानां विदुषां नानाशास्त्रविदां सतां श्रीहरे कृष्ण सुधियां स्वागतं स्वागतं मुदा। तेषां आचार्याणां वयं तु स्वागतं कुर्मः, परन्तु प्रतिदिनं ते सर्वेषां विदुषां हृदयकन्दरम् उन्मादयन्ति। तादृशानां विद्वद्वराणां स्वागतं अस्माभिरत्र विहितम्। अपेक्षामहे तेषां कण्ठतः मनोहरां अभिनवां भारतीं समाकर्णयितुम्। द्वितीयतः अद्य विषयः वर्तते भारतीय दर्शने ख्यातिवादः। एवं भूते महनीये विषये जे विद्वत्प्रवराः अस्मान् उद्बोधयिष्यन्ति ते भवन्ति ब्रजकिशोर त्रिपाठी महोदयाः। तेषां वयं स्वागतं कुर्मः। श्रीमद् ब्रजकिशोराणां काव्यमार्गे विराजतां सादरं स्वागतं कुर्वे ख्यातिवादे त्रिपाठिनाम्। एवं भूतानां विद्वद्वराणाम् अस्माकं स्वागतं सुस्वागतं। पुनश्च कार्यक्रमे संगताः सन्ति अनेके विद्वांसः श्रीसुधाकरमिश्राणां
विवेकादि विपश्चिताम् सर्वेषां स्वागतं कुर्वे संगतानां सभास्थले केषाञ्चित् विदुषां नामानि अस्माभिः श्रुतानि अस्माकं आयोजकानां बुद्धेश्वर षडङ्गी महोदयानां कण्ठतः किन्तु एतान् विहाय अपरे अनेके विद्वांसः एवं भूते कार्यक्रमे संयोज्य आत्मानं परमानन्दम् अनुभवन्ति तेषां सर्वेषां वयं स्वागतं कुर्मः अपरे जे बुधवराः सभायाम् अत्र संगताः तेषां सुस्वागतं प्रीत्या व्यासपीठे मनोहरे जयतु भारतम् जयतु संस्कृतम्। आचार्याणामपि स्वागतं व्याहरामः प्रमोदचन्द्र महोदयानाम्। इदानीं सत्पथि महोदयः आगमिष्यन्ति कालान्तरे, अतः विषयवस्तु उपस्थापनार्थम् अहम् अनुरुन्धे। अस्माकं ये अद्य आधारपुरुषाः सन्ति महामान्याः विद्वांसः दार्शनिकाः आचार्य ब्रजकिशोर त्रिपाठी महोदय। यत्र ख्यातं जगत् सर्वं निर्विशेषे परात्मनि अनिर्वाच्यं स्वमात्मानं चिद्रूपं प्रणमामि तत्। साहित्ये सरसे शुभाव भरिते पाणिनिपज्ञे तथा न्याये काणभुजे विशेष महिते शास्त्रे गतिश्चाचला बौद्धे बुद्धिमतां परीक्षणयुते येषां गुरूणां त्रिधा तान् श्रीपारसनाथ नाम विदुषो वन्दे द्वेदान् अहम्। सर्वप्रथमं गुरुचरण कमलयोः सादरं सविनयं सनतिं च प्रणामाञ्जलिं वितीर्य भवतां समेषां पुरस्तात् अहम् आत्मनः उपस्थितिं करोमि। यथा समन्वयक महाशयेनोक्तम् मयि नाहं तथा श्रावं तेषां महामान्यानाम् अहं जिह्रेमि स्म। तेषाम् इदं सौहार्दं यत् ते मयि एतादृशं भावं स्थापयन्ति। सर्वप्रथमम् अहं व्यासश्री परिवारस्य ये केचन पदाधिकारिणः सदस्याः तेषाम् आधमर्ण्यं बिभर्मि जे मामपि अस्मिन् विदुषां समवाये किञ्चित् ज्ञातुं समुपस्थापयन्। सर्वप्रथमम् अहम् अस्याः विदुषां सभायाः सभाध्यक्षम् आचार्य हरे कृष्ण सभाध्यक्षाणाम् आचार्य हरे कृष्ण शतपथी महाशयानां पूर्व कुलपतिचराणां भुवनेश्वर विश्वविद्यालयस्य धन्यवादं करोमि। तदनन्तरम् आचार्य प्रशांत कुमार महला महाशयानां रायगंज विश्वविद्यालयस्य सम्मानितयोः विदुषोः डॉक्टर विवेक कर्मकार महाशयानाम् अथ च अस्माकं सुहृद्वर्याणां सुधाकर मिश्राणां च
धन्यवादं वितरामि यत्ते माम् अस्मिन् कार्यक्रमे अपि समायोजयन्। तदनन्तरं समन्वयक महामान्यानां नैकेषु शास्त्रेषु कृतभूरि परिश्रमाणां षडंगी महाशयानां विश्रुतानां शास्त्राध्ययनाध्यापने श्रुतं मया पूर्वं यत्ते अहर्निशं शास्त्रावलोकने तत्पराः विराजन्ते तानपि अहं धन्यवादं करोमि यत् ते माम् अत्र समायोजयन्। अद्य यो हि विषयः भारतीय दर्शनेषु ख्यातिवादः सः महान् गूढ़तमः सर्वेष्वपि प्रायः भारतीय दर्शनेषु उल्लिखितः यथा शास्त्रं यथाभिमतं यथा सिद्धान्तं च नाहं विद्वान् सविनयं प्रार्थये नाहं विद्वान् अहं विद्यार्थी परम अत्र अहं समुपस्थितोऽस्मि आत्मनः वचः पावयितुं भवतां समेषां वचसि निवेश्य यथा उक्तम् आचार्येण खड्दर्शनाचार्येण वाचस्पति मिश्रेण धामत्यां मंगलाचरणावसरे आचार्य कृति निवेशनम अपि अवधूतम बचो अस्मदादीनां रथ्योदकमिव गंगा प्रवाहपातः पवित्रयति यथा रथ्योदकं मिलित्वा गंगा जले गंगा जलम भवति तथैव सदूषणापि मम वाणी भवतां सर्वेषां विदुषां वाण्या सम्मिल्य पवित्री भविष्यति इति अहं विश्वसिमि। इदानीम् अहं विषये आगच्छामि। पूर्वमेव उक्तं नाहं तादृशः विद्वान् परन्तु गुरुचरण कमलयोः उपविश्य यत् किंचित् अवगतं तत् सर्वेषां पुरस्तात् उपस्थापयिष्यामि। प्रायः शास्त्रेषु अनेकाः ख्यातयः प्रसिद्धाः वर्तन्ते परन्तु पंचख्यातयः एव प्रायः अधीयन्ते अध्याप्यन्ते च। श्लोकद्वयं तत्र वर्तते प्रायः सर्वैः पठितमेव। आत्मख्यातिः असत्ख्यातिः अख्यातिः ख्यातिरन्यथा तथा अनिर्वचन ख्यातिरित्येतत् ख्याति पंचधा। केषां शास्त्राणाम् इमाः ख्यातयः सिद्धान्तरूपेण स्वीकृताः तत्र श्लोकान्तरं वर्तते। योगाचारो माध्यमिकास्तथा मीमांसकोऽपि च नैयायिकोऽद्वैतिनश्च ख्यातिरेताः क्रमाज्जगुः। अग्रे वदिष्यामः। सर्वप्रथमं ख्याति शब्दं यदि व्याकरण शास्त्र दृष्ट्या वयं जानीमः तर्हि अदादौ
धातुद्वयं वर्तते ख्या प्रकथने इति चक्षिंग ख्याय इति च उभयोः धातोः अक्तिनि आदेशे भावे करणे वा ख्याति शब्दः निष्पद्यते। यदि भावे अक्तिन् प्रत्ययः स्यात् तदा ख्यानं ख्यातिः अथ च करणे यदि अक्तिन् प्रत्ययः स्यात् अकर्तृ चकारके संज्ञायाम् इति सूत्रेण तदा ख्यायते अनया इति ख्याति। तदा ख्याति शब्दस्य शाब्दिकः अर्थः अस्ति ज्ञानमिति, परन्तु रूढ्या अयं शब्दः भ्रमे विपर्यये च वर्तते। यत् भ्रमात्मकम् अयथार्थं ज्ञानं भवति तस्मिन् ख्याति शब्दः प्रयुज्यते शास्त्रकारैः। तस्मात् ख्याति भ्रम इति। भ्रममाश्रित्य ये सिद्धान्ताः याः प्रक्रियाः समुपचरिताः शास्त्रेषु ताः सर्वाः ख्याति वादस्य विषयाः। तो एवं अस्ति। प्रायः ज्ञानं द्विविधं स्वीक्रियते, यथार्थ ज्ञानम अयथार्थ ज्ञानम च। अर्थमनतिक्रम्य वर्तमानं यद् ज्ञानं तद् यथार्थं ज्ञानम, अर्थमतिक्रम्य यद् ज्ञानं वर्तते तद् अयथार्थं ज्ञानम। तो यथार्थ ज्ञानम स्मृति अनुभवश्च, अयथार्थं ज्ञानम संशयः विपर्ययश्च। अथवा केचित् एवमपि स्वीकुर्वन्ति यद् ज्ञानं त्रिविधः भवति, अनुभवः स्मृति विपर्ययश्च। स्मृतिरपि द्विविधा, प्रमात्मिका अप्रमात्मिका च। यदि स्मृति अनुभवात् व्यतिरिक्ता तर्हि प्रमात्मकं ज्ञानं यद् भवति तस्येदं लक्षणं भवति अनधिगत अबाधित विषयं ज्ञानं प्रमा। और यदि स्मृति प्रमा भवति तर्हि स्मृति यदि प्रमात्मिका प्रमायां न स्वीक्रियते तर्हि प्रमायाः लक्षणं भवति अनधिगत अबाधित विषयकं ज्ञानं प्रमा। यदि स्मृति अपि प्रमायां स्वीक्रियते तर्हि प्रमायाः लक्षणं भवति अबाधित विषयं ज्ञानं प्रमा, बाधित विषयं ज्ञानं च अप्रमा। तेन अबाधित विषयं यद् ज्ञानं प्रमात्मकं तच्चतुर्विधं प्रत्यक्षम् अनुमानम् उपमानं शाब्दश्च। स्मृतेश्च लक्षणं संस्कार मात्रजन्यं यज्ञानं तत्तांसोल्लेखी सा स्मृति। एवं ज्ञान विषये काचित् चर्चा समुपस्थापिता सर्वैः ज्ञायते एव। इदानीम् अहं ख्याति विषये किंचित वक्तुम् ईहे। तत्र सर्वप्रथमं या अख्यातिः सा प्राभाकरैः मीमांसकैः स्वीक्रियते। प्राभाकराः मीमांसकाः रामानुजाश्च
यथार्थमेव ज्ञानं सर्वमपि ज्ञानं यथार्थमेव भवति इति ते स्वीकुर्वन्ति। सर्वमपि ज्ञानं यथार्थं भवति इति रामानुजानां प्रभाकराणां च मतमस्ति। सर्वे प्रत्ययाः यथार्थाः, ज्ञानं च द्विविधं भवति, स्मृतिः अनुभवश्च। ते कथयन्ति यदि ज्ञानमपि विपर्यस्येत, ज्ञानम यतो हि विज्ञाने अनाश्वासे सर्वव्यवहारस्य अनाश्वास प्रसंगः ज्ञानत्वाविशेषात् यथार्थेपि प्रत्यये लोको न विश्वसेत। अतः अयथार्थं किमपि ज्ञानम् अयथार्थः कोऽपि प्रत्ययः न भवति। सर्वे प्रत्ययाः यथार्थाः। यदि सर्वे प्रत्ययाः यथार्थाः तर्हि भ्रमात्मके ज्ञानं का गतिः? ते कथयन्ति भ्रमात्मके ज्ञानमपि ज्ञानद्वयं वर्तते। इदं प्रत्यक्षम् इदमाकारं यद् ज्ञानम् इदमिति तत्प्रत्यक्षम् रजतं च यद् ज्ञानं तत् सा स्मृतिः। शुक्ति शकलो शुक्तिखंड इंद्रिय संप्रयोगात् इदम इति प्रत्यक्षम् अथ च काच कामलादि दोष दूषित लोचन संप्रयोग जन्यात् अर्थात दोषवशात् विशेषाग्रहणं तत्र भवति। दोषेण इदमर्थे शुक्तित्वेन शुक्तेः ग्रहणं न भवति। दोष युक्त इंद्रिय संप्रयोगात् इदं यत् प्रत्यक्षं ज्ञानम् इदमाकारं तत्र विशेषांशस्य ग्रहणं न भवति। शुक्तित्वेन शुक्तेर्ग्रहणं न भवति, किंतु पुरोवर्तित्वेन शुक्तेर्ज्ञानं भवति। अथ च तेनैव दोषेण उद्बोधक संस्कार सचिव दोष दूषित दोषेण चाकचिक्यादि रागादि दोषेण या स्मृतिर्ज्ञानं भवति रजतस्य तस्यां स्मृतावपि तत्पांशस्य ज्ञानं न भवति। तेन तत्र ब्रह्मात्मके ज्ञाने पुरोवर्तिनः शुक्तेः संप्रयुक्तस्यापि विशेषस्य अनाकलनं सुक्तित्वस्य अनाकलनं भवति दोषवशात्। अथ च असन्निकृष्टं यत् रजतं देशान्तरस्थं कालान्तरस्थं च तत्र दोषवशादेव तात्कालिकत्वस्य तत्तांशस्य स्मृतिर्न जायते। तर्हि इदं ज्ञानद्वयं तत्र वर्तते। विशेषानाकलितं पुरोवर्ति इदमाकारं ज्ञानं तत्तांशानासमावेशी स्मृतिश्च उभे अपि ज्ञाने निरन्तरोत्पन्नयोः आनयोः ज्ञानयोः
यो असंसर्गाग्रहः अनयोः ज्ञानयोः कोऽपि सम्बन्धः नास्ति तेन असंसर्गाज्ञानेन निरन्तरोत्पन्नयोः ज्ञानयोः भ्रमत्वव्यवहारः भवति इति तेषां सिद्धान्तः। तत्र हि प्रत्यक्ष रूपस्य ग्रहणस्य अथ च स्मरण रूपस्य विवेचकत्वं तत्र न भवति। अतएव असंसर्गस्य अग्रहः अविवेकः तन्मूलं यज्ञानं तद्भ्रमात्मकं भवति इति हि तेषां प्रभाकराणां मीमांसकानां सरणिः। ते कथयन्ति नैव केवलं भ्रमात्मके ज्ञाने अपितु यत्र कुत्रापि संसर्गग्रहः भवति तत्र सर्वत्र अभेदग्रहो वा भवति तत्र सर्वत्र असंसर्ग अग्रहादेव ज्ञानं भवति एकात्मकं ज्ञानं। ते कथयन्ति नीलो घटः नीलाभिन्नः घटः यत् एकं ज्ञानं स्वीक्रियते अभेद रूपं तादात्म संबंधावच्छिन्न नीलत्वाश्रयी यत् घटात्मकं ज्ञानं तत्रापि असंसर्ग अग्रहादेव अभेदात्मकं ज्ञानं भवति इति तेषां मतम् अस्ति। अनेन सिद्धान्तेन तेषाम् अनुमानं सम्पद्यते। विमताः प्रत्ययाः यथार्थाः प्रत्ययत्वात् घटोऽयम् इति सम्मत प्रत्ययवत्। तेषाम् अनुमानं विमताः प्रत्ययाः अयं पक्षः यथार्थत्वम् इति साध्यं प्रत्ययत्वात् हेतुः घटोऽयम् इति सपक्षम् उदाहरणम्। अनेन अनुमानेनापि ते सर्वाण्यपि ज्ञानानि यथार्थत्वेन एव जानन्ति। तेन भ्रमे ज्ञानद्वय स्वीकारात् अख्यातिवादः तेषां सिद्धान्तः। अख्यातिवादः नयर्थः अत्र न ख्याति अख्याति अर्थात तेषां मते ज्ञानं यथार्थमेव भ्रमात्मकं न भवति। अत्र केचित् कथयन्ति एतत् न युज्यते न स्वीक्रियते। कथम इति चेत् यदि कथयन्ति आचार्याः तेषां खण्डने यत् यदि भ्रमात्मके ज्ञाने ज्ञानद्वयं स्वीक्रियेत तर्हि पुरोवर्तिनि प्रवृत्तिर्न जायेत। यदि तत्र रजते स्मृतिः स्वीक्रियते तर्हि तत्तांशस्य तत्र कालस्य तत्र देशस्य यत् रजतं तत्रैव प्रवृत्तिर्जायेत न पुरोवर्तिनि सुक्तौ। जायते च पुरोवर्तिनि सुक्तौ प्रवृत्तिः एतेन वयं विद्मः यत् इदं
ज्ञानद्वयं नास्ति अपितु एकमेव ज्ञानम्। अपि च लोके वयं पश्यामः यत् क्वचिदपि असंसर्गाग्रहेण प्रवृत्तिर्न भवति। सर्वत्रापि प्रवृत्तिः संसर्गग्रह पूर्विकैव भवति। कुर्वन्ति असंसर्गाग्रहेण प्रवृत्तिर्भविष्यतीति तदपि न युक्तम्। यदि असंसर्गाग्रहादेव प्रवृत्तिर्भवेत् तर्हि यत्र वयं शब्दार्थं व्यवहारात् जानीमः, यथा कश्चन जिज्ञासुः उत्तम वृद्धेन प्रयुक्तेन शब्देन प्रवृत्तस्य मध्यम व्यवहारस्य व्यवहारं दृष्ट्वा उत्तम वृद्धा प्रयुङ्क्ते वाक्यं गामानय। मध्यम वृद्धा उत्तम वृद्धस्य वाक्यं श्रुत्वा गामानयति। तदनन्तरम् उत्तम वृद्धः वाक्यन्तरं ब्रवीति गाम बधान अश्वमानय। मध्यम वृद्धः गाम स्थूणायां बद्ध्वा पुनः अश्वम आनयति। अथ च यः जिज्ञासु बालकः सः उत्तम वृद्धेनोच्चरितेन वाक्येन मध्यम वृद्धस्य व्यवहारं दृष्ट्वा गवादीनां शब्दानां गवाद्यर्थेषु पशौ गोः शब्दस्य अभिधां वृत्तिं वाच्यतां च अनुमीनोति। यदि असंसर्गाग्रहादेव प्रवृत्तिर्भवेत् तर्हि मध्यम वृद्धस्य व्यवहारं पश्यतः विवित्सोः अनुमानं न जायेत। अनुमानाद्रिते च शब्दार्थावगमो न भवेदिति। अतएव मन्यते यत् असंसर्गाग्रहात् न प्रवृत्तिर्भवति। अथ च दृश्यते यत् भ्रमात्मकं ज्ञानं बाधितं भवति। यदि तत्र ज्ञानद्वयं वर्तेते उभे च ज्ञाने यथार्थे स्तः तर्हि बाधः कस्य भवति? बाधितं च भवति। अत एवापि असंसर्गाग्रहः न भवति। अथ च योऽयं यदिदम् अनुमानम् उपस्थापितं विमताः प्रत्ययाः यथार्था प्रत्ययत्वात् घटोऽयमिति सम्मत प्रत्ययवत् तत्रापि अनेके दोषाः संभवन्ति। यदि अत्र उच्यते यत् विमताः प्रत्ययाः यत्पक्षरूपेण उपस्थापिताः ते प्रत्ययाः यदि भ्रमरूपाः तर्हि स्वमत विरोधः। अथ च यदि भ्रमरूपाः न स्वीक्रियते तर्हि पक्षस्य असिद्धत्वात्
हेतो आश्रया सिद्धि अनुमानानुदय पक्षस्यैव सिद्धत्वात्। यदि अयथार्थ व्यवहार ज्ञानम यत्तत् अत्र विमत प्रत्यय रूपेण स्वीक्रियते तर्हि ईश्वरवादी मते, ईश्वरवादिनां नैयायिकानां मते सर्वमपि ईश्वर ज्ञान विषयं भवति। तर्हि अयथार्थ व्यवहारस्यापि ईश्वर ज्ञान विषयत्वात् ईश्वर ज्ञानं च सर्वं यथार्थं भवति। तर्हि अयथार्थ ज्ञान व्यवहार विषये अपि यथार्थत्व सिद्धेः सिद्ध साधनता भवति। एवं वेदांतिनां मते इदं रजतं यद् ज्ञानं तत्र इदमंशे यथार्थत्वं स्वीक्रियते, अतएव आंशिकं सिद्ध साधनं भवति। एवं प्रकारेण बहवः दोषाः समुपस्थापिताः तेन अख्यातिवादः प्रभाकराणां न युज्यते इति यत्र तत्र शास्त्रे निरूपितम्। अनन्तरं मीमांसकानामपि केषाञ्चित् कौमारिलानां विपरीत ख्यातिवादः स्वीक्रियते। सिद्धान्तोऽयं न्यायशास्त्रानुकूलत्वं भजते। येषां मते भ्रमात्मकं ज्ञानं भेदाग्रह पूर्वकं न भवति, परंतु भेदात्मकं ज्ञानं विपरीतग्रहः वर्तते। येषां मते सुक्तये भ्रमे सुक्तौ अथवा भ्रमात्मके ज्ञाने सुक्तेः अन्यथा अन्य प्रकारेण ज्ञानं भवति, रजतत्व प्रकारेण ज्ञानं भवति। कश्चित् ब्रवीति यत् घटस्य सर्वदा घटत्वेनैव भानं भवति न पटत्वेन। तर्हि कस्यचित् वस्तुनः कस्यचित् विषयस्य अन्यथात्वानि ज्ञानं कथं भ्रमे भवति? तैरुच्यते मीमांसकैः कौमारिलैः दोषवशात्। तत्र सहकारी कारणं भवति दोषः। काचकामलादिः इंद्रिय दोषः, चाकचिक्यादि रागादिः। तो चाकचिक्यादि दोषवशात् इदमर्थे सुक्तौ रजतत्व प्रकारकं ज्ञानं भवति। अथ च तो अथ च तेनैव दोषेण सहकारी कारणेन स्मृते रजते चाकचक्यादि दोषेण उद्बुद्ध संस्कारात् स्मृते रजते तत्तांशस्य प्रमोषः भवति। तेन प्रमुष्ट सुक्तित्व तत्त्वांशयोः सुक्तिरजतयोः अथवा इदं रजतयोः विशिष्टं ज्ञानं जायते। इदं रजतम् इति भ्रमे दोषात्
चाकचिक्यादि काच कामलादि दोषात् पूर्ववर्तिनि इदमर्थे शुक्तित्व प्रमोषः भवति अथ च स्मृते रजते तत्तांश प्रमोषः भवति। ज्ञानयोः विशिष्टम एकमेव ज्ञानम भवति इदम रजतम इति। एकम इदम ज्ञानम भूयान विषयः मन्ये समयः अल्पीयान अतएव किंचित सूत्र रूपेण अहम वदामि यत् सर्वाः ख्यातयः द्विधा विभजितुं शक्यन्ते। अपूर्णम अथवा अज्ञानम आश्रित अथ च अन्यथा ज्ञानम आश्रित एवं च विज्ञानवादम आश्रित अनिर्वचनीयवादम आश्रित। यदि सर्वेषां दर्शनानां वयं विभागं कुर्मः तर्हि प्रायः वस्तुवादः, विज्ञानवादः, अनिर्वचनीयवादः वादत्रयोवादाः समुपतिष्ठन्ते। केचित् दर्शनानि वस्तुवादम् आश्रित्य प्रवर्तन्ते, केचित् विज्ञानवादम्, केचित् च अनिर्वचनीयवादम्। तर्हि वस्तुवादे ख्याति विषये मतद्वयं वर्तते, अपूर्ण ज्ञानम अज्ञानम वा। आंग्ल भाषायां तत्र शब्दः नॉन एप्रिहेंशन अथ च अन्यथा ज्ञानम मिस एप्रिहेंशन। तत्र प्रभाकराः, प्राचीन सांख्याः, रामानुजाश्च अपूर्ण अज्ञानम आश्रित्य वर्तन्ते। अथ च नैयायिकाः, कुमारिलाः, उत्तर सांख्याः, जैनाश्च अन्यथा ज्ञानम आश्रित्य वर्तन्ते। बौद्धाः, योगाचाराः विज्ञानवादम आश्रित्य वर्तन्ते। अथ च शून्यवादिनः, माध्यमिकाः, वेदान्तिनश्च अनिर्वचनीयवादम आश्रित्य भ्रमात्मकं ज्ञानं विवेचयन्ति। तर्हि यथा नैयायिकाः अन्यथा ज्ञानम् आश्रित्य भ्रमं विवेचयन्ति तथैव विशिष्टं च एकं ज्ञानं स्वीकुर्वन्ति। न तथा यथा प्रभाकराः ज्ञानद्वयं स्वीकृत्य असंसर्गाग्रहं मत्वा भ्रमं विवेचयन्ति तथा न ते विवेचयन्ति। ते इदं रजतम् इति एकं विशिष्टं ज्ञानं किमपि जायते। तथैव कुमारिलाः अपि किंचित रूपेण भेदं कृत्वा न पूर्णं किंतु न्यायस्य एव शरणिं स्वीकुर्वन्ति। ते अपि दोषेण स्मृतस्य रजतस्य तत्तांश प्रमोषं स्वीकुर्वन्ति। अथ च इदमर्थस्य सुक्तेः सुक्तित्व प्रमोषं स्वीकुर्वन्ति। उभयोः ज्ञानयोः इदं रजतयोः विशिष्टं दोषात् प्रमुष्ट सुक्तित्व तत्वांशयोः इदं रजतयोर्विशिष्टं किमपि ज्ञानं जायते। अतएव अयमपि अन्यथा ज्ञानम्। येषां ख्यातिः विपरीत ख्यातिः उच्यते। मंडन मिश्रस्य एकं किमपि ग्रन्थं गूढतमं
वर्तते विभ्रम विवेक इति। तत्र विभ्रम विवेके तेषाम् आचार्याणां कारिका अस्ति एकांत सत्ये का भ्रांतिः असत्ये किं प्रकाशताम् द्वयानुगुण्याद् वृद्धानां सम्मता ख्यातिरन्यथा। विभ्रम विवेकस्य अयं कारिका अस्ति। तर्हि इयं ख्यातिः विपरीत ख्यातिः अस्ति। तत्र विपरीतस्य ख्यातिः का? अत्र विपरीत इति शब्दस्य को अर्थः? विपरीत इति शब्दस्य अयमेव अर्थः यत्र क्वचित् विशेषणांशं विशेष्यांशं वा त्यक्त्वा यदि ज्ञानं भवति तर्हि इदं ज्ञानं विपरीत ज्ञानं। यथा घटस्य ज्ञानं घटत्व प्रकारक घट विशेष्यताकं ज्ञानं घट ज्ञानं भवति सर्वत्र। स्वं प्रकारताकं किमपि ज्ञानं न जहति। स्मृतिरपि सर्वत्र तत्तांसं समुल्लिखत्येव, परंतु भ्रमात्मके ज्ञाने किमपि वैपरीत्यं भवति। इदं रजतम् इत्यत्र इदमर्थः दोषवशात् सहकारी कारणवशात् सुक्तित्वं त्यक्त्वा समुपतिष्ठते। अथ च स्मृतं यद रजतं तत्र स्मृतिः अपि स्वभावं परित्यज्य तत्तांशं प्रमुष्य रजतत्वेनैव उपस्थितं भवति विशेष्यं विहाय। इदं तु किंचित् वैपरीत्यमस्त्येव। अतएव इयं ख्यातिः विपरीत ख्यातिः भवति। मान्याः समन्वयक महोदयाः निवेद्यन्ते यत् पूर्वम् उद्दिष्टः समयः स तु पूर्णताम्। अस्तु सर, अस्तु, चिंता मास्तु, सारतया एव उपस्थापयन्तु। अस्ति 5 निमेषानन्तरमेव वयं पर्यालोचनं करिष्यामः। अच्छा अच्छा अच्छा, ठीक है। तदनन्तरम् असत्ख्यातिवादः कः? असत्ख्यातिवादः बौद्धानां माध्यमिकानां शून्यवादिनां। यतोहि इदं रजतम् अत्र असत् एव रजतम् आभासते इति तेषां सिद्धान्तः। कथं तत्र असत्त्वम्? यदि तत्र रजतं सदैव ख्यायेत तर्हि नेदं रजतम् इति उत्तरकालिकेन ज्ञानेन तस्य बाधा न भवेत्, बाध्यते च। अतएव असदेव ख्यायते, तत्र रजतत्वं बाध्यते। तर्हि तत्र उच्यते किं बाध्यते? रजतत्वं बाध्यते इदन्त्वं वा। तैरुच्यते तैकथ्यते यत् उभयं बाध्यते, रजतत्वमपि बाध्यते इदन्तापि बाध्यते। नहि खपुष्पे असति खपुष्पधारी पुरुषः कश्चन भवति। यदि कश्चन वदेत यत् खपुष्पः असत् परन्तु तन्मालाधारी पुरुषः सत् इति तु न भवितुमर्हति। यदि खपुष्पः एव असति तर्हि खपुष्पमालाधारी पुरुषोऽपि असत्
अतएव यदि रजतत्वं नेदं रजतमिति उत्तरकालिकेन ज्ञानेन बाध्यते तर्हि रजतत्व प्रकारकं रजतत्वं यत् प्रकारं तं दधत् इदन्त्वमपि यद् विशेष्यं तदपि बाध्यते, उभयं बाध्यते। इदं रजतं ज्ञानं शून्यम्। न केवलम् इदं रजतं भ्रमात्मकम् एव ज्ञानं शून्यम् मिथ्या ज्ञानवशात् अविद्यावशात् संवृत्तिबलात् भासते, अपितु सर्वः अपि प्रपञ्चः संवृत्तिबलात् अविद्यावशात् भासते। यथा वेदान्तिनः अविद्यां स्वीकुर्वन्ति तथैव ते शून्यवादिनः माध्यमिकाः संवृत्तिं स्वीकुर्वन्ति। शब्दान्तरमेव अथवा पर्यायवाचिनौ इमौ शब्दौ न कापि विप्रतिपत्तिः। संवृत्तिः संवृणोति इति संवृत्तिः। संवृत्तिरियम् अनिर्वचनीया यथा वेदान्तिभिः स्वीक्रियते। सर्वं शून्यं शून्यम् इति यत् तत्त्वं तत्तत्त्वं संवृणोति, अतएव इयं संवृत्तिः रुच्यते। सा च द्विविधा, मिथ्या संवृत्तिः, सत् संवृत्तिः अथवा लोक संवृत्तिः। यथा वेदान्तभिः तूला विद्या मूला विद्या च स्वीक्रियते तथैव माध्यमिकैः अपि तथ्य संवृत्तिः, लोक संवृत्तिः अथवा मिथ्या संवृत्तिः। तो भ्रमात्मकं यद् ज्ञानं यत्र इदं रजतं नेदं रजतम् इति ज्ञानेन बाधः जायते, सा संवृत्तिः मिथ्या संवृत्तिः। यत्र तु ज्ञानेन शून्यता ज्ञानेन प्रपंच बाधा भवति तर्हि प्रपंचस्य संवृत्तिः सत् संवृत्तिः लोक संवृत्तिः तु भवति। तो साम्प्रतिकम् इदं स्वीक्रियते। तर्हि तेषां मते कथं भ्रमात्मकं ज्ञानं जायते? ते कथयन्ति आसादेव इदं समग्रं जगत् आभासते। कथं? मिथ्या संवृत्त्या। यथा केशोन्द्रुकः अथवा गंधर्वनगरम् आकाशे कदाचित् वयं पश्यामः यत् कश्चन नगरं भवति, दृश्यते, परन्तु तत्र किमपि नगरं नास्ति। अतएव च केशोन्द्रुक अयम् इदं तु यदा कदाचित् वयं बहु समयात् तिष्ठामः अनन्तरं च बहु समयात् उपविशामः अनन्तरं च वयम् उत्थाय किंचित् चलितुम् इच्छामः, तदा वयं पश्यामः यत् अस्माकं नयनयोः पुरस्तात् अंधकारः जायते। तत्र च केशसदृशा कापि आकृतिः अपि आभासते, सा केशोन्द्रुक इति। किंचित् कालानन्तरं तद् विलीयते। तो अयमे केशोन्द्रुक इति कथ्यते। तो केशोन्द्रुक इति तत्र सत्यं नास्ति, तत्र कोऽपि केशः नास्ति, परन्तु आभासते। अतएव तो यथा केशोन्द्रुक इति गंधर्व नगरम इति असदेव आभासते, तथैव इदं सर्वं भ्रमात्मकं प्रमात्मकं च यज्ञानं ते च विषयाः सर्वे मिथ्याः असदेव आभासन्ते। अत्र केचित् वदन्ति यत्
असद भाषणे अपि कोपि किमपि अधिष्ठानं स्वीकर्तव्यमेव, निरधिष्ठानं च भ्रमः न भवति। तत्रापि तेषां कथनमस्ति, इदम् एव उदाहरणम् आश्रित्य यथा गन्धर्वनगरस्य आभासः यथा च केशोन्नृकस्य आभासः निरधिष्ठानकः एव तथैव भ्रमात्मके ज्ञाने आवश्यकं न भवति यत् किमपि अधिष्ठानं स्यादिति। कश्चन यदि वेदेत यत् तत्र आकाशम् अधिष्ठानम् अस्ति तर्हि अयं खण्डने कथितुं इदं तु तैः स्वीक्रियते यत् निरधिष्ठानं भ्रमं निरधिष्ठानकं भ्रमं भ्रमः निरधिष्ठानकोऽपि भवितुम् अर्हति, परन्तु तस्य खण्डने कथितुं शक्यते किमपि किमपि ज्ञानं निरधिष्ठानकं न भवति। ये केशून्द्रक ज्ञानं गन्धर्वनगरं ज्ञानं तत्रापि आकाशमेव अधिष्ठानम्। अथ च केशोन्द्रुके नेत्र प्रान्तावष्टम्भे सति एवं कृते सति नेत्ररश्मयः एव केशोन्द्रुकस्य अधिष्ठानं भवति इति। किमपि ज्ञानं निरधिष्ठानकं न भवति। अतएव माध्यमिकानां योऽयं वादः असत्ख्यातिवादः निरधिष्ठानकम् असदेव आभासते तन्न युक्तम्। अथ च बौद्धानाम् अयं सिद्धान्तः यत् चतुर्भ्यः सहकारी समनंतर आलंबन अधिपति सहकारी समनंतर आलंबन रूपेभ्यः चतुर्भ्यः प्रत्ययेभ्यः चित्त चैत्ताः उत्पद्यन्ते। तत्र यत् असत् ज्ञानम् असत् यत् केशून्द्रक इति एभिः चतुर्भिः अपि प्रत्ययैः नोत्पत्तुं शक्यन्ते। कथमिति चेत् आलम्बन प्रत्ययः अधिपति प्रत्ययः यथा चक्षु इंद्रियादयः इदं रजतं यत् असत् ज्ञानं भवति तत्र अधिपति प्रत्ययेन इंद्रियादिना उत्पत्तुं न शक्नोति। सारांशं प्रति इदानीं मन्ये कालः गच्छति, सारांशं प्रति गच्छामश्चेत् परम्। तो अयं तु अस्तु। योगाचार विज्ञानानां मते तत्र विज्ञानवादिनः बौद्धाः द्विविधाः निराकारवादिनः साकारवादिनश्च। तत्र साकारवादिनः बौद्धाः कथयन्ति यत् सर्वमपि बाह्य विषयं यत् जगत् तद् विज्ञान रूपमेव। वासना सहकारेण अनादिवासनया अविद्यया विज्ञानं तु साकारमेव। तो अनादिवासनया विज्ञानं बाह्यत्वेन साकारेण रूपेण च जायते इति तेषां
इति तेषां योगाचाराणां स्थितिः। अतएव तेषां ज्ञानम् स्वप्न विषयकं ज्ञानं यथा स्वप्ने किमपि न भवति, अस्माकं ज्ञानमेव कामिन्यादि रूपेण परिणमते, तथैव व्यवहारेऽपि भ्रमात्मके अभ्रमात्मके वा आन्तरं यद् ज्ञानं तदेव बाह्य घटपटादि आकारेण विव्रियते साकारमेव ज्ञानम्। अतएव येषाम् आत्मख्याति इति अयं शब्दस्तु न युज्यते। येषां मते विज्ञान ख्यातिरेव वक्तव्य, परन्तु आत्म इति विज्ञानमेव क्रियते। अन्यथा ख्यातुश्च विदन्तेव सर्वे। तत्र इदं येषां नैयायिकानाम् अयं सिद्धान्तः, इदं रजतं विशिष्टम् एकमेव ज्ञानं, यथा पूर्वोक्तं विपरीत ख्याति विवरणे। तत्र दोषवशात् ज्ञान लक्षण प्रत्याशत्या च रजतत्वं पुरोवर्तिनि सुक्तौ भाषते। तो शुक्ति संप्रयोगेण दोषोपहितेन्द्रियेण च सुक्त्यात्मना गृहीते पूर्ववर्ती पदार्थे दोषवशात् रजतत्वेन भानम्। तर्हि इदम् एकमेव ज्ञानं दोषवशात् तत्र रजतत्वं ज्ञान लक्षण प्रत्याशत्या भाषते इति। अन्यथा ख्यातिवादिनः वेदान्तिभिश्च अनिर्वचनीय ख्यातिः स्वीक्रियते। अत्र अनिर्वचनीयं किमपि रजतं समुत्पद्यते वेदान्तिनां। यदा पूर्वं मयैव उक्तं यत् ख्यातिमाश्रित्य किञ्चित् वक्ष्ये, पश्चात् अहम् अचिन्तयं यत् भूयान् अयं विषयः एकमेव शास्त्रं यदि विचारयेम तर्हि होराद्वयपर्यन्तं समयम् अपर्याप्तं। सर्वेषां शास्त्राणां किमपि स्पर्शः कथं भविष्यति इति अहं सर्वान् प्रार्थये यत्ते क्षंस्यते मां यत् एतादृशम् अहं विषयम् अवलम्ब्य किञ्चित् वक्तुम् इहाम् अकरवम्। तर्हि इदानीं सर्वेषां विदुषाम् आशीर्वादम् अहं ग्रहीष्यामि। यच्च किमपि सप्ताह पर्यन्तम् अधीतं, यतो हि अत्र महान्तः विद्वांसः समवेताः सन्ति। अतएव अहं भिया अहर्निशम् अध्ययनम् अकरवं यत् तेषां पुरस्तात् किं वक्ष्यामि। तर्हि इदानीं सर्वे यत् प्रश्नं करिष्यन्ति, यदि अहं तान् प्रश्नान् समाधातुं शक्ष्यामि तर्हि वरम्, अन्यथा अन्ये महान्तः विद्वांसः तेषां प्रश्नानां समाधानं करिष्यन्ति इत्येव सर्वान् पुनः प्रणमन् प्रार्थयन् च विषय विस्फोरणं नातिदूरं कर्तुम् अहम् अपारयम् इति सर्वान् प्रणम्य पुनः विरमामि नमामि च। श्रुतं भवद्भिः तलस्पर्शि विदुषाम् आचार्याणामेव मीमांसा दर्शनमुररीकृत्य कुमारिल भट्ट महोदयानां प्रभाकर गुरु महोदयानां मतमुररीकृत्य विशेषतया बौद्धानां यत् मतं वर्तते तानि सर्वाणि मतानि संक्षिप्य आचार्यैः आदौ तु स्वल्पतया एव समुद्र बेला दर्शनाय नीतवन्तः, किन्तु परस्मिन् पर्याये अगाधे समुद्रे सम्पात्य
पुनश्च तत्र तस्मात् कथम आनेष्यन्ति तदेव ते चिन्तयन्ति अस्माभिः तदेव अनुभूतः। मान्याः भवन्तः एव वदन्ति क्षमां देहि वा अत्र क्षमा प्रदातव्या इति, किन्तु सा क्षमा अत्रैव ख्याति भवेत्। क्षमैव ख्यातिरहो भो मान्याः शास्त्रवगाहिनः। अत्र यदि क्षमा शब्दस्य प्रयोगः क्रियते भवतां कृते वा भवतां मुखारविदात् आगच्छति सा एव क्षमा ख्यातिः भवेत्। किमर्थमिति कृते भवन्तः शास्त्रावगाहिनः वैखर्या समलं कृताः वयं सर्वे। भवद्विधानां विदुषां या वैखरी तया तु वयं सर्वे समलं कृताः। वन्दामहे मुदा बुधान् वन्दामहे मुदा बुधान्। अन्यः वस्तुतः सम्यक्तया एव विषयस्य उपस्थापनं भवद्भिः कृतम्। एकस्य विषयस्य यदा विचारः क्रियते अहं जाने येषां सविधे शास्त्रज्ञानम् अस्ति तेषां कृते परमाणु विस्फोरणमिव भवति। आदौ तु वयं चिन्तयामः न किमपि अस्ति केवलं 5 निमेषेन समापयिष्यामः, किन्तु तथा नास्ति। सर्वेषां विषयाणां चर्चा यदा चलति तदा तु आदौ तु तटप्रदेशे उषित्वा वयं किमपि किमपि वदामः, तदा चर्चा चलति तु अगाध समुद्रे पतित्वा कुतः गमिष्यामः, केन प्रकारेण तस्मात् एव आगमिष्यामः इत्येव चिन्ता भवति। अतः भवतां चरणारविन्दे व्यासश्री परिवारः नौति। अपरं च अत्र इदानीं युवानः विद्वांसः सन्ति। तत्र कश्चन प्रश्नः अपि भवतां मित्रवर्येण ब्रजकिशोर त्रिपाठी महोदयेन एव महोदयेन अत्र प्रोक्तम्। अहं तु अनुरुन्धे इदानीं सुधाकर मिश्र महोदय प्रश्नम् उपस्थापयिष्यन्ति, तदनन्तरं तत्र विमर्शः भविष्यति। सत्यमिदं वयं धन्यधन्याः, यतोहि तत्र ख्यातीनां भ्रमः, भ्रमूनां यत्किमपि नास्ति तस्य उपस्थापनं, नास्ति तस्य पुनः उपस्थापनम् इति महत् कष्टकरं। पुनः तस्य दार्शनिकदृष्ट्या उपस्थापनम् इतोपि महत् कष्टकरं। सामान्यरूपेण कथनं तु भिन्नं, परन्तु दार्शनिकदृष्ट्या भ्रमस्य आलोडनं यैः कृतम् एभ्यः आचार्येभ्यः सत्यं वयं सर्वे हृदयपक्षतः धन्यवादं वितरामः। तत्र आचार्यः प्रश्नः आसीत् यत् अयथार्थज्ञानं, भ्रमात्मकज्ञानं, स्मृत्यात्मकं ज्ञानं यानि ज्ञानानि एवं रूपेण विद्यन्ते, किं तेषाम् अज्ञानम् इति व्यवहारः भवितुं शक्यते? कुत्र? यथा अयथार्थज्ञानं, भ्रमात्मकज्ञानं, स्मृत्यात्मकं ज्ञानम्, एतेषां ज्ञानानां कृते किम् अज्ञानम् इति वयं व्यवहर्तुं शक्नुमः? नहीं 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 नहीं, यद् यथार्थ ज्ञानं तत्र भ्रमा इति व्यवहारः कथमपि भवितुं नार्हति। अयथार्थ ज्ञानं यथा पूर्वमेव उक्तं, तत्र ज्ञानं द्विविधं, यथार्थम् अयथार्थं च। यथार्थं ज्ञानम् अपि द्विविधं भवति, स्मृति अनुभवश्च। अनुभवोऽपि चतुर्विधः, प्रत्यक्षम्, अनुमानम्, उपमानम्, शाब्द इति। तर्हि तत्र स्मृतिः अपि यथार्थ ज्ञाने एव पतति, परन्तु सा स्मृतिः न अनुभव रूपा। यतोहि यदि यथार्थ ज्ञान जन्य संस्कारेण उत्पन्ना यदि स्मृतिः स्यात् तर्हि यथार्था स्मृतिः स्यात्। यदि यथा कश्चित् ब्रवीति नदी कूले पंच फलानि सन्ति, तो पुनः सः कश्चन श्रुत्वा कश्चन जनः तत्र नदीकूलं गच्छति, तत्र च पंच फलानि अवाप्नोति। अनन्तरं बहुदिनानन्तरं सः स्मरति
नदीकूले पंच फलानि सन्ति इति। तर्हि इयं या स्मृतिः सा यथार्थ ज्ञान जन्य संस्कार मात्र जन्या अस्ति। अतएव इयं स्मृतिः यथार्था स्मृति। परंतु श्रुत्वैव आलस्यं कृत्वा कश्चन न गतस्तत्र नदीकूले पंच फलानि वस्तुतस्तु तत्र पंच फलानि न सन्ति। भ्रमात्मकं यद् ज्ञानम् अयथार्थस्य यो एकः भेदः विपर्य इति। विपर्य ज्ञानम् तस्मिन्नेव भ्रम इति व्यवहारः भवितुम् अर्हति, न सर्वेषां ज्ञानानां कृते। हाँ, भवतां प्रश्नः भवितुम् अर्हति यत् ख्याति शब्दः अहम् अपि अविचारयम् यत् ख्याति शब्दस्य तु वस्तुतः अर्थः शाब्दिकाया व्युत्पत्तिः तया शाब्दिकया व्युत्पत्तिश्चु ख्यातिर्ज्ञानमिति। ख्याति शब्दस्य शाब्दिकः अर्थः ज्ञानमिति। परन्तु ख्यातिः भ्रमात्मके ज्ञाने प्रयुज्यते। कथमिति ख्या प्रकथने अथवा चक्षिं आख्याने उभाभ्यामपि धातुभ्यां करणे अक्तिं प्रत्यये सति भावे अक्तिं प्रत्यये सति ख्याति शब्दः निष्पद्यते। तर्हि ख्याति शब्दस्य प्रकथनं ज्ञानमेव अर्थः। परंतु ख्याति शब्दः न हि सर्वेष्वपि ज्ञानेषु प्रयुज्यते परंतु भ्रमात्मके एव ज्ञाने। कथमिति चेत् अहम् अविचारयम् यत् मन्ये रूढ्या योग रूढ्या वा किंचित् समाधानं तु अपेक्षते एव, रूढ्यैव भवितुमर्हति। यतो हि ख्याति शब्दस्य तु शाब्दिकम् अर्थं तु ज्ञानमेव, परन्तु कथं भ्रमात्मके ज्ञाने इयं प्रयुज्यते रूढ्या। तर्हि हाँ, पुनः यदि प्रश्नाः सन्ति विवेक यदि प्रश्नः प्रश्नद्वयमस्ति। प्रश्नाः अनुक्तार्थविषयक प्रश्नाः न सन्ति, उक्तार्थविषये एव प्रश्नाः। आदौ कथयामि ब्रजकृष्णत्रिपाठी वर्येभ्यः प्रणामान् विज्ञापयामि। बहु रुचिकरं व्याख्यानमिदं। विशेषतः मीमांसकमतन्यक्कार विषये तदीयः यः विचारः प्रशंसार्हः, अतः महोदयेभ्यः प्रणामान् विज्ञापयामि। तत्र अस्माभिः ज्ञायते यत् यथा ख्यातिः प्रतिपाद्यते मीमांसकैः कुमारिलभट्टपादैः, यत् तत्र ज्ञानद्वयं वर्तते, ज्ञानद्वयोः विवेक अग्रहपूर्वकः भवति भ्रमः, यथा आचार्यैः प्रतिपाद्यते। तत्र तैः प्रतिपाद्यते यत् इदम् इति शुक्तेः इदम् अंशः यः भवति विशेषांश प्रमोषपूर्वकग्रहणं यः इदम् अंशः तद् यथार्थज्ञानं। किञ्च रजतमिति स्मृतेः अंशः सोऽपि यथार्थः। मम प्रश्नः, इदानीं यदा इदं तादात्म्येन रजतं भासते, आं जानीमहि यत् भिन्नं ज्ञानद्वयम् उच्यते च विवेक अग्रह पूर्वकः व्यवहारः भवति इदं रजतमिति। मम प्रश्नः, इदं रजतमिति व्यवहारे एव इदं रजतम् इति योऽयं व्यवहारः, इदं रजतम् इति यदिदं ज्ञानम् इदं तादात्म्येन रजतस्य भासो वा अथवा रजत तादात्म्येन इदन्तायाः भासो वा इति यदिदं ज्ञानं तद् ज्ञानं कथं तैः यथार्थत्वेन स्वीक्रियते। यथा रामानुजाचार्यैः किञ्च प्राभाकरैः सर्वमेव ज्ञानं यथार्थमिति उच्यते। इदानीम् अस्य ज्ञानस्य यथार्थत्वं ते कथं प्रतिपादयिष्यन्ति? कुतो ममायं प्रश्नः इति चेत् अद्वैतवेदान्तिभिः अपि अङ्गीक्रियते। इदम् इति योऽयं सामान्य अंशः, सः अंशः यथार्थः, तस्मिन् विषये संशयः नास्ति। परन्तु यदा रजत तादात्म्येन इदन्तायाः भानं भवति
इदं रजतमिति तदा सम्पूर्णं ज्ञानं मिथ्या भवति। अतः यदिदं नाम कुमारिलानां प्रतिपादनं यत् इदं रजतमिति विशिष्टम्, अहं न पृच्छामि इदमिति रजतमिति भिन्नं भिन्नं ज्ञानं, यदा इदं रजतम् इति एव प्रसङ्गः, तस्य प्रसङ्गस्य तैः यथार्थत्वं कथं प्रतिपादयितुं शक्यते इति प्रथमम्। हाँ, भवतां प्रश्नः यत् मीमांसकानां कुमारिलानां मते इदं रजतम् इति एकं यद् ज्ञानं तत् कथं एकमिति ज्ञानं कथं भवितुमर्हति? यतोहि आचार्य तद् ज्ञानं यथार्थं कथं भवितुमर्हति? ते कथयन्ति किल सर्वमेव ज्ञानं यथार्थमिति। इदानीं रामानुजानां प्रतिपादनं भिन्नम् अस्ति। ते कथयन्ति इदं रजतम् इत्यत्र रजते पञ्चीकरणात् परं केचन अंशाः रजते अपि सन्ति, किञ्च शुक्तौ अपि सन्ति। इदानीं शुक्तौ विद्यमानः अंशाः रजते भासन्ते, अतः तत् मिथ्यात्मकं नास्ति इति तेषां प्रतिपादनं। प्राभाकराणां कुमारिलभट्टानां कीदृशम् अत्र प्राभाकराणां कीदृशं प्रतिपादनम् यत् इदं रजतमिति ज्ञानं? भवतां प्रभाकर मते प्रश्नः कुमारिल मते वा? प्राभाकर मते, यतः ते एव अख्यातिम् अङ्गीकुर्वन्ति। हाँ, तत्र मया पूर्वमेव उक्तं तत्र एकं ज्ञानं नास्ति, तत्र ज्ञानद्वयं स्वीक्रियते। अथ च तयोः ज्ञानयोः यो विवेकः तस्य अग्रहः स्वीक्रियते, असंसर्गाग्रह इति। अतएव अयं वादः अख्यातिवादः, न ख्यातिः ख्यातिर्भ्रमः इति, न भ्रमः। तेषां मते भ्रमे अपि ज्ञानद्वयमेव, उभे अपि ज्ञाने यथार्थे एव भवतः, परन्तु अत्र उच्यते कैश्चित् खण्डने यद्भोः उभौ यदि कुत्रचित् दूरे उभे वनस्पति यदि तिष्ठेते, दूरतः वयं पश्यामः ते उभे वनस्पति अभिन्ने दृश्येते, तर्हि किम असंसर्गाग्रहेण उभे अपि वनस्पति किमेकं भवति? नहीं। अयं तु खण्डने कथितुं शक्यते। वास्तुतः तत्र ज्ञानद्वयं न तत्र ज्ञानद्वयमेव स्वीक्रियते, असंसर्गाग्रहादेव तत्र भ्रमः उपपादयितुं शक्यते। आचार्य, असंसर्ग अग्रह इति पदस्य यः अर्थः, असंसर्गस्य अग्रह नाम संसर्गस्य ग्रहणं, संसर्गस्य ग्रहणं नाम इदं किञ्च रजतम् उभयोः वस्तुगत्या संसर्गः नास्ति, परन्तु निषेध मुखेन उच्यते नैतत्सारं यत् निषेध मुखेन यत् उच्चार्यते तस्य पर्यवसानं विधौ स्यात्। निषेध मुखेन यत् उच्यते तस्य यथा अपोहः, बौद्धानां सिद्धान्ता भवता स्वीक्रियते अपोहः, तैः अपोहै अपि अतद् व्यावृत्तिरूपः अपोहः स्वीक्रियते। अथ च मान्याः यदि समयं दास्यन्ति कदाचित् मया कार्यं कृतं ज्ञानस्त्री मित्र निबन्धावलौ तत्र भूयान् विषयः अपोह विषये प्रचालितः तैः आचार्यैः यदि वयं पठामस्तत्र तर्हि यथा भवन्तः कथयन्ति तत्रापि प्रकारान्तरेण विधौ एव पर्यवसानं भवति, परन्तु शब्दतः ते न कथयन्ति। अस्तु, तर्हि विवेकः इदानीं किं वदते? विवेक महोदय, भवन्तः किं भवेत् इति चिन्तयन्ति तदुच्यताम्। अहं कथयामि। वस्तुस्तु मम प्रश्नः अहं जानामि यत् इदमिति भिन्नं ज्ञानं, रजतम् इति भिन्नं ज्ञानं।
अहं जानामि विवेक अग्रहपूर्वकं भवति व्यवहारः। मम प्रश्नः, इदं रजतम् इति योऽयं व्यवहारः सः सत्यात्मकः भवितुं नार्हति, सः भ्रमात्मकः एव। इदानीं ये प्राभाकराः सन्ति तेषां मते यदि इदं भवेत् यत् सर्वमेव ज्ञानं यथार्थं, तर्हि इदं तादात्म्येन प्रतीयमाने रजते यदिदं ज्ञानं तस्य सत्यात्मकत्वं ते प्रतिपादयितुं न शक्ष्यन्ते इति मम प्रतीतिः। अन्यस्य प्रकारता अन्यस्य विशेष्यता, तो अनयोः प्रकारता विशेष्यतयोः यः असंसर्गाग्रहः सः प्रभाकरैः स्वीक्रियते। अस्तु आचार्यः विवेक अस्तु एवं तत्रैव क्वचित् भ्रान्तिरपि प्रमा इति नैयायिकाः वदन्ति किल, क्वचित् भ्रान्तिरपि प्रमा। तत्र भ्रान्ति ख्याति अनयोः कश्चन भेदः अस्ति अथवा तत्समानः। क्वचित् भ्रान्तिरपि प्रमा, अयथार्थे ज्ञाने अपि प्रमाणं कर्तुं शक्यते। यावत् काल पर्यन्तम् असर्पभूतायां रज्जौ सर्पत्व ज्ञानम् अस्ति तावत् काल पर्यन्तं सा रज्जु एव सर्पः भवति। तथैव तु व्यक्तिविवेकार्थः वस्तुतः अस्मिन् प्रसङ्गे आगमिष्यति न वा न जाने, किन्तु तथैव तत्रैव उक्तं यावत् काल पर्यन्तम् अस्माकं मनसि रज्जौ सर्पत्व ज्ञानम् भवति तावत् काल भीतिः आगच्छति। क्वचित् भ्रान्तिरपि प्रमा इति, तत्र भ्रान्तिपदस्य ख्याति इत्यर्थस्य अथवा तद् ज्ञानम् आहारे ज्ञानं भवति। अत्र प्रामाण्यवादः स्वीकर्तव्यः। यत् प्रामाण्यवादः परतः अप्रामाण्यं सफल प्रवृत्ति, तो यदा यावत् सफल प्रवृत्ति निष्फला प्रवृत्तिर्च न जायते तावत् भ्रांति अख्याति रूपम ज्ञानं प्रमात्मकं भवति। आमामां तदेव तत्र यावत् वयं प्रकाशं कंचित न आनीमहि सर्परूपेण आत्मान् भीषयत्येव। सर्पस्य विकारान् अपि जनयति सर्वं भवति। वयं पलायनमपि कुर्मः परन्तु सर भीतिः आगच्छति एतदर्थं तु। तो तथैव अत्र भ्रान्तिज्ञानमेव ख्यातिज्ञानमेव तत्र। अस्तु तर्हि अपरः एकः प्रश्नः विवेकः समयस्तु समागतः। वदतु विवेक। तत्र एकम् अनुमानं प्रदत्तमासीत्, विमताः प्रत्ययाः यथार्थाः प्रत्ययत्वात् यथार्थप्रत्ययवत्, नाम अयं घटः इति यथार्थप्रत्ययवत् इति अनुमानं प्रदत्तं। तस्मिन् प्रसङ्गे तद् अनुमानखण्डनावसरे भवद्भिः ईश्वरवादिनां नैयायिकानां यत् खण्डनं तदुक्तं। तत्र भवता यत् प्रतिपादितं तस्य सारः मया यथा गृहीतः उच्यते यत् अयथार्थमपि यत् ज्ञानं तस्यापि ईश्वरज्ञानविषयत्वात् यथार्थत्वम् आपद्यते इति मया तावत् बुद्धं। यत् यदेव ज्ञानम् उच्यते तैः प्रतिपाद्यते ब्रह्मभूतं यत् ज्ञानं तेषामपि ईश्वरज्ञानविषयत्वात् यतः ईश्वरस्य अतीत अनागत वर्तमान सकलविषयकं नित्यज्ञानं तिष्ठति, अतः तदपि ज्ञानं यथार्थताम् आपद्येत। इदानीं मम अयं प्रश्नः न, मम अयं ज्ञातुम् इच्छा जिज्ञासा, अहं स्वयं ज्ञातुमिच्छामि यत् नैयायिकानां पक्षेपि अयं पर्यनुयोगः भवितुम् अर्हति किल, यत् तैः अपि यत् अयथार्थज्ञानं स्वीक्रियते तदपि ईश्वरज्ञानविषयत्वात् तस्यापि यथार्थता आपद्यते किल। नहीं, मया तत्र विकल्पाः समुपस्थापिताः समय संकीर्णतावशात् मयं विषयस्य विस्फोरणम् अकृत्वैव अग्रे अहं गतवान्। तत्र
विमताः प्रत्ययाः यथार्थाः प्रत्ययत्वात् सम्मत प्रत्ययवत् योऽयं यथार्थ सर्वेषां प्रत्ययानां यथार्थत्व स्वीकरणे अनुमानं समुपस्थापितं प्राभाकरैः मीमांसकैः तस्य अनुमानस्य दोषप्रदाने प्रतिवादिना विकल्पाः समुपस्थाप्यन्ते। प्रथमोऽयं विकल्पः यत् अत्र विमताः प्रत्ययाः के भ्रमरूपाः अथवा प्रमारूपाः। यदि भ्रमरूपाः स्वीक्रियते तर्हि तव मत विरोधः। प्रभाकरस्तु भ्रमात्मकं ज्ञानं स्वीक्रियते एव न, अतएव इदं न स्वीकर्तुं शक्यते यत् अस्मिन् अनुमाने विमताः प्रत्ययाः यथार्थाः प्रत्ययत्वात् सम्मत प्रत्ययवत् अत्र पक्षरूपेण विमताः प्रत्ययाः भ्रमरूपेण न स्वीकर्तुं शक्यते। ये तो भवतां सिद्धान्त एव न। अथ च यदि प्रमात्मकं ज्ञानं तर्हि पक्षस्य असिद्धिः सिद्ध साधनता वा। अथ च यदि प्रभाकरः वदेत् यत् अयथार्थ व्यवहार ज्ञानम् अथवा अयथार्थ व्यवहार हेतु यः प्रत्ययः सः एव विमतः प्रत्ययः अत्र पक्ष रूपेण उपस्थाप्यते अस्माभिः इति प्रभाकराः यदि वदन्ति तर्हि तत्र दूषणं क्रियते यत् ईश्वर ज्ञानस्य ईश्वर ज्ञानं सर्व व्यवहार हेतु तर्हि अयथार्थ ज्ञान व्यवहारस्य अपि हेतुः ईश्वर ज्ञानम्। अथ च ईश्वरस्य यद् ज्ञानं तत् यथार्थमेव भवति न अयथार्थम्। मया कथ्यते अयमेव पर्यनुयोगः नैयायिकानां कृतेपि किं गणना कर्तुं शक्यते? कथं? नैयायिकैस्तु अयम् इदम् अनुमानमेव न दीयते। यत् मतं यत् ईश्वरज्ञान विषयत्वात् अयं यः व्यवहारः तस्य यथार्थ विषयत्वं। नैयायिकस्य व्यवहारः कः भविष्यति? इदानीं विवेकः आम् तत्र ईश्वरेच्छा शक्ति इति प्रसंगे तत्र यथा नदी पर्वतादि इत्यादयः संज्ञाः विद्यन्ते परन्तु अस्मदादयः ये पितामहादयः तेषामपि नामानि विद्यन्ते तर्हि तत्र ईश्वरस्य संकेतः नास्ति। तस्मिन् असत्यपि किं भवति तत्र शक्तेः व्यवहारः भवति। सत्यम्। अतः परवर्तिनि काले स्वीकृतं किल यत् इच्छा एव शक्ति, तत्र ईश्वरेच्छा इति ईश्वरांशः यथा लौकिकः यः व्यवहारः तत्र ईश्वरस्य इच्छा अस्ति परन्तु तस्मिन् लौकिकव्यवहारे अपि तत्र लोकव्यवहारस्यापि तत्र सत्ता विद्यते। तर्हि लोकव्यवहारस्य सत्तामधिकृत्यापि तत्र प्रमादिव्यवहारः सम्पादनीयः। तत्र प्रमाणमपि अस्माकं तत्र ऋषयः यथा तत्र एक माने द्वादशे अहनि नाम कुर्यात् इत्यादि आसीत् प्रामाण्यात् नाम कर्मणीयं सत्यव्यवहारः तथैव लोकव्यवहारम् अपि अधिकृत्य तत्र ईश्वरस्य सत्ता सत्यपि मानवानां यः व्यवहारः तं व्यवहारम् अधिकृत्य तत्र भ्रमादीनां योगः अयोगः भवितुं शक्यते इति अस्माकं तत्र यद् ज्ञानं तद् मया निवेदितम्। तरङ्गी महाभागाः
त्रिपाठी महाभागानां यत् मतं तदेव श्रुत्वा वयं समापयामः। अस्तु अस्तु बहु शोभनमेव शास्त्रार्थ सभा तु सफली जाता आचार्याणां चरणकमले उषित्वा वयं तावत् शास्त्र चर्चाम् इदानीं कुर्मः। कदाचित् वस्तुतः न्याय मीमांसादि शास्त्रेषु बहवः शङ्काः सन्ति। तत्र शङ्कानां समाधाने अपि महत् आनन्दः महान् आनन्दः जायते, नास्ति अत्र सन्देहस्य अवसरः। अस्तु तर्हि इदानीं समन्वयक अस्माकं तु प्रतिस्पन्द उपस्थापनार्थं प्रशान्त कुमार महला महोदयाः सन्ति, ते सम्प्रार्थ्यन्ते 5 निमेषाभ्यन्तरे एव प्रतिस्पन्दम् उपस्थापयन्तु। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। व्यासश्री परिवार पक्षतः समायोजितायां शास्त्रसभायां जे भवन्ति अस्माकं सभापतयः समेषाम् अस्माकं गुरवः प्रातस्मरणीयाः। तत्र बहुषु विश्वविद्यालयेषु तत्र कुलपति पदवीम् अलङ्कुर्वाणाः आचार्याः हरेकृष्ण सत्पथी महोदयाः यद्यपि ते अद्य कार्यवशात् अत्र अनुपस्थिताः सन्ति। समस्या एव कुह श्रूयते कथयन्तु। अत्र अद्य जे आधारपुरुषत्वेन विराजन्ते ते भवन्ति उत्तरप्रदेशे अवस्थितस्य केशव प्रसाद मिश्र राजकीय महिला महाविद्यालयस्य प्रांशुपाल महोदयाः आचार्याः ब्रजकिशोर त्रिपाठी महोदयाः। पुनश्च अत्र प्रश्नानां समाधानार्थं जे विद्वांसः उपस्थिताः सन्ति तत्र स्कॉटिश चर्च महाविद्यालयस्य विवेक कर्मकार महोदयाः अपि च अत्र श्री सीताराम वैदिक आदर्श महाविद्यालयस्य प्रसिद्धाः वैयाकरणाः सुधाकर मिश्र महोदयाः ते अत्र उपस्थिताः सन्ति। अत्र सभायां बहु सम्यक् रूपेण तत्र त्रिपाठी महोदयैः आलोचितं ख्यातिवाद विषये। अस्माकम् अद्य आलोच्य विषय आसीत् भारतीय दर्शने ख्यातिः वा ख्यातिवादः। तत्र तेन सम्यक् रूपेण आलोचितं यद्यपि अयं महान् अयं विषयः कठिनतम अयं विषयः ते यथा अद्य आलोचितवन्तः तत्र अन्यथा ख्यातिः अख्यातिः आत्मख्यातिः असत्ख्यातिः अनिर्वचनीय ख्यातिः। तत्र अन्यथा ख्यातिं तत्र नैयायिकाः जैनाः अपि च भाट्टमीमांसकाः स्वीकुर्वन्ति। अख्यातिवादं तत्र प्राभाकर मीमांसकाः स्वीकुर्वन्ति। आत्मख्यातिं बौद्धाः स्वीकुर्वन्ति। अनन्तरम् आगच्छामि। तत्र बौद्ध सम्प्रदाय तत्र 4 सम्प्रदायाः सन्ति। असत्ख्यातिं माध्यमिकाः अनिर्वचनीय ख्यातिम् अद्वैतवादिनः स्वीकुर्वन्ति। तैः आलोचितं तत्र ख्याति शब्दस्य अर्थः भवति ज्ञानं। यद्यपि माने ज्ञानं वर्तते तथापि भ्रमे विपर्यये अपि वर्तते। माने परसेप्चुअल एरर इति कथ्यते। भ्रमात्मके ज्ञाने प्रयुक्तोऽयं वा ख्याति शब्दः रूढ्या वा अस्य भ्रम रूप अर्थ अत्रापि ज्ञायते। ख्याति शब्दस्य अर्थ ज्ञानं तैः उक्तं। तत्र आत्मख्याति असत्ख्याति अख्याति ख्यातिरन्यथा तथा निर्वचन ख्याति रीत्येतत् ख्याति पंचकम् एवं प्रकारेण तैः आलोचितं। पुनश्च विज्ञान शून्य मीमांसा तर्काद्वैत विदाङ्गमतम् अर्थात् अत्र ख्याति पंचकम् येषां मतं तत्र विज्ञानवादिनः स्वीकुर्वन्ति, शून्यवादिनः स्वीकुर्वन्ति, मीमांसकाः स्वीकुर्वन्ति, तार्किकाः स्वीकुर्वन्ति, अद्वैत वेदान्तिनः अत्र स्वीकुर्वन्ति। तत्र ख्याति शब्दस्य व्युत्पत्ति प्रसंगे ख्यायते अनया इति ख्याति नाम ज्ञानं। तत्र
अक्तिन् प्रत्यय अकर्तरि च कारके संज्ञायां पुनश्च अत्र करणे अर्थे अपि च भावे अर्थे तीन प्रत्यये अत्र ख्याति शब्दस्य निष्पत्तिर् भवति इति तैः आलोचितं। तत्र ज्ञानं द्विविधं भवति, यथार्थ ज्ञानम् अयथार्थ ज्ञानं भवति। तत्र विस्मृतिः अपि वर्तते, तत्र संशयात्मकं विपर्यात्मकम् अपि ज्ञानं वर्तते। तैः आलोचितं तत्र अख्याति विषये प्राभाकराः रामानुजाचार्याः अख्याति वादं स्वीकुर्वन्ति। तेषां मते सर्वं ज्ञानं यथार्थं भवति, अयथार्थं ज्ञानं किमपि नास्ति। अस्मिन् विषये तु महती चर्चा अभवत्। तत्र विवेक महोदयैः तत्र सम्यक् आलोचितम्। अस्माकं मनसि या शंका वर्तते तैः उपस्थापितं। यदि सर्वं माने यथार्थं भवति तर्हि इदं रजतं कथं, तर्हि अत्र भ्रमात्मकं ज्ञानं कथं भवति वा तत्र कः सम्बन्धः, अस्मिन् विषये अपि तैः विवेक महोदयैः सम्यक् प्रश्नम् उत्थाप्य समाधानम् अपि विहितं। तत्र भेदेन तत्र मुख्यतया वादत्रयम् अस्मिन् विषये तत्र असत्ख्यातिं माध्यमिकजगाचारः स्वीकरोति, तत्र आचारः बौद्धाः स्वीकुर्वन्ति। अख्यातिवादं तत्र प्राभाकरमीमांसकाः स्वीकुर्वन्ति, अन्यथा ख्यातिं नैयायिकाः स्वीकुर्वन्ति। अस्मिन् विषये तैः सम्यक् आलोचितं, बहु आलोचितं तैः। पुनश्च अनिर्वचनीय ख्यातिं तत्र अद्वैतवादिनः, the object is neither sat nor asat but indescribable, that means अनिर्वचनीयम्। एवं प्रकारेण तैः आलोचितं। यथा गन्धर्वनगरम्, अस्मिन् विषये तैः सम्यक् उदाहरणं प्रतिपादितं। गन्धर्वनगरं यथा गन्धर्वनगर वस्तुतः नास्ति, तत्र केवलं भ्रम भवति, तस्य स्थितिः नास्ति। तथैव जगदिदं मिथ्या रूपेण प्रतिभासितो भवति अस्माकं सविधे, अस्माकं समीपे। एवं अपि च इदं रजतम् एतत् असत् ज्ञानं कथं भवति, अस्मिन् विषये तैः सम्यक् आलोचितम्। अत्र मन्ये अस्माकं चर्चा शास्त्र सभायाः अत्रैव सफली भवति, यतोहि अत्र बहवः प्रश्नाः आसन्। तत्र अस्माकं मनसि ये प्रश्नाः आसन् तत्र सुधाकर महोदयैः प्रतिपादितं, तत्र विवेक महोदयैः अपि प्रतिपादितम्। अपि च तेषां प्रश्नानां सर्वेषां प्रश्नानां समाधानं तत्र त्रिपाठी महोदयैः सम्यक् रूपेण अत्र उपस्थापितं। मन्ये अत्र जे तावत् श्रोतारः सन्ति, जे तावत् गवेषकाः सन्ति, जे तावत् अध्यापकाः प्राध्यापकाः, जे तावत् अत्र अंशग्रहीतारः सन्ति, समेषां कृते उपकाराय भविष्यति, अत्र नास्ति सन्देहस्य लेशः। इति हेतोः सर्वेभ्यः अहं साधुवादं कृतज्ञतां विज्ञाप्य तत्र विरमामि, यतोहि समयस्य स्वल्पवशात् अत्रैव अहं विरमामि। नमो नमः। बहु शोभनं। प्रशांत महला महोदया भवन्ति अस्माकं व्यासश्री परिवारस्य वरिष्ठाः सदस्याः। प्रायशः मान्यानां ब्रजकिशोर त्रिपाठी महोदयानां सारः सम्यक्तया एव तैः उपस्थापितः। इदानीं धन्यवादस्य कालः, धन्यवादार्पणस्य कालः समागतः। तिरुपति विश्वविद्यालयस्य आचार्य प्रदीप कुमार वाघ महोदया सन्ति, ते सम्प्रार्थ्यन्ते इदानीं धन्यवादवाक्यम् उपस्थापयन्ति। नमस्ते। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अस्माकम् अद्यतन कार्यक्रमे अस्माकं परम आदरणीयाः अस्माकं पूर्वतन कुलपतयः, सम्प्रति विश्वविद्यालये ये कुलपतयः भवन्ति आचार्य हरिकृष्ण सत्पति महोदय कार्यवशात् नागतवन्तः, अतः तेषाम् आशीर्वचनात् वयम् अद्य वञ्चिताः। तथापि अस्माकं व्यासश्री परिवारपक्षतः वयं तेषां कृते कृतज्ञता पुरस्सरं प्रणति पुरस्सरं तेषां कृते धन्यवादं ज्ञापयामि। तथैव कार्यक्रमे अस्मिन् आगतानाम् अतिथीनां कृते ये स्वागतं कृतवन्तः आसु कवयः भवन्तु, आचार्य प्रमोद
चंद्रमिश्र महोदयाः तेभ्यः महोदयेभ्यः अस्माकं व्यासश्री परिवारपक्षतः अहं धन्यवादं ज्ञापयामि। अस्य कार्यक्रमस्य ये आधारपुरुषाः भवन्ति भारतीयदर्शने ख्यातिम् अमुं विषयं स्वीकृत्य ते तत्र व्याख्यानं कृतवन्तः अतीव सम्यक् रूपेण। अतः तेभ्यः महोदयेभ्यः अपि अहम् अस्माकं व्यासश्री परिवारपक्षतः धन्यवाद ज्ञापनं करोमि। एवं अस्यां व्याख्यानमालायां प्रश्नोत्तर कार्यक्रमं सुचारुतया निर्वहणं कृतवन्तौ डॉक्टर विवेक कर्माकर महोदयः एवं डॉक्टर सुधाकर मिश्र महोदयः। तेभ्यः महोदयेभ्यः अपि अहम् अस्माकं व्यासश्री परिवारपक्षतः धन्यवादं ज्ञापनं करोमि। एवं भारतीय दर्शने ख्याति अमुं विषयम् आधारीकृत्य ये प्रतिस्पन्दनं कृतवन्तः डॉक्टर प्रशांत कुमार महाला तेभ्यः महोदयेभ्यः अपि अहम् अस्माकं व्यासश्री परिवारपक्षतः धन्यवादं ज्ञापनं करोमि। अस्य कार्यक्रमस्य ये समन्वयकाः भवन्ति मध्य गुरुचरणाः डॉक्टर उदयसर सळङ्गी महोदयः माम् अवसरं दत्तवन्तः धन्यवादम् अर्पणं कर्तुं। तदर्थं तेभ्यः गुरुचरणेभ्यः अपि मध्य हार्दिकं प्रणतिपुरस्सरं तेषां चरणकमलतले धन्यवादं ज्ञापनं करोमि। अत्र विविध विश्वविद्यालय महाविद्यालय तस्मात् ये आगतवन्तः ये विद्वांसः छात्राः ये श्रोतारः सर्वेभ्यः अहं व्यासश्री परिवारपक्षतः धन्यवाद ज्ञापनं करोमि। तथैव अत्र विराजन्ते अस्माकं तत्र मध्ये गुरुचरणः डॉक्टर भगवान् सामन्तराय महोदयः डॉक्टर उमाकान्त पंडा महोदयः तेभ्यः गुरुचरणेभ्यो कृतज्ञतां पूर्वकं धन्यवादं ज्ञापनं करोमि। अत्र सर्वेभ्यः ये भागगृहीतारेभ्यः ये श्रोता गणाः भवन्ति सर्वेभ्यः अहं पुनः एकवारं धन्यवादं कुसुमाञ्जलि वितनोमि। धन्यवादाः प्रदीप बाग महोदयेभ्यः धन्यवादवाक्यं व्याह्रियते। इदानीं शान्तिपाठस्य कालः समागतः। अहम् अनुरुन्धे अस्माकं ये निर्देशकाः सन्ति आचार्य उमाकान्त पण्डावर्यः शान्तिपाठम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसा पुरस्तात् मे कविदित्वा मृत्युमाङ्गीति नन्यापन्था विद्यते यथाय प्रदभ्यो परिपालयन्तं न्यायेन मार्गे न महिषा ब्राह्मणेभ्यो शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु। शांति अंतरिक्षं शांति पृथिवी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। इदानीं सर्वे अनम्यूट कुर्वन्तु। वयं तावत् संस्कृतज्ञाः अस्माकं परम्परा भवति विश्वशान्ति कामना। अतः सर्वे मिलित्वा एव विश्वशान्ति निमित्तं प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे सर्वेभ्यः नमो नमः। नमो नमः। अस्तु आगामिनी भद्र विषय अस्ति पुराणेषु दारुब्रह्म। नीलाचलनाथ जगन्नाथः
एव दारुब्रह्म रूपेण ख्यातः, अतः पुराणेषु दारुब्रह्म अमुं विषयम् उदीकृत्य शास्त्रसभा भविष्यति, तत्र भवतां सर्वेषां सहयोगः काम्यते। अपि च आचार्य ब्रजकिशोर त्रिपाठी महोदया व्यासश्री पक्षतः सम्प्रार्थ्यन्ते यत् तेषां यत् वचनामृतं तत् लिखिताकारेण यदि भवन्तः प्रेषयिष्यन्ति, वयं तावत् तस्य प्रकाशनं कृत्वा परवर्तिनि काले यदि अस्माकं युवानः विद्वांसः आगमिष्यन्ति तेषां कृते प्रयच्छामः। तेषां महान् उपकारः स्यात्। भवतां यत् व्याख्यानं तत्तु अमृतमयमेव। पुनः पुनः भवतां चरणारविन्दे नम्य विरमामि। अस्तु। समय